नमो वः। अद्य अहम् आगता अस्मि ठाणेनगरे ब्रह्माण्ड् इत्यत्र वीडु नाम उपहारगृहे। कानि कानि पदार्थानि सन्ति अत्र पश्यामः। एतस्य उपहारगृहस्य फिल्टर् काफी बहु प्रसिद्धा। कानि कानि पदार्थानि सन्ति? इड्लिका, पायसं, दोसा, फिल्टर् काफी। एवं वा? एतस्य उपहारगृहस्य विशेषः पदार्थः कः? कदलीवट्टकम्। एवं वा? आनयतु। स्वादुः दृश्यते। वट्टकं तु बहु स्वादिष्टम्। एतेषां विशेषव्यञ्जनमपि खादामि। स्वादिष्टम्। कापि कथमस्ति? मधुरा। अत्र खाद्यपदार्थाः बहु महार्गाः, परन्तु स्वादिष्टाः सन्ति। पश्यतु, कियत् सुन्दरं भित्तिचित्रम्। केरलराज्ये एव आगता इति भासते। अत्र एकवारं तु आगत्य अनुभवन्तु। पुनर्मिलामः।